सर्वेभ्यो नमो नमः। वैदिक साहित्यस्य परिचयः इत्यस्मिन् पाठे भवतां समेषां स्वागतम्। भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा इति वचनानुसारेण भारते संस्कृतं संस्कृतिश्च उभये प्रतिष्ठते उच्चस्थानम् अलङ्करोति। सम्पूर्णे भूमण्डले समुपलब्धेषु विविधाः भाषागत प्राचीनग्रन्थेषु वेदः सर्वेभ्यः प्राचीनतमः इति सर्वैः एव अङ्गीक्रियते। वेदपदेन संहिता, ब्राह्मण, आरण्यक, उपनिषत् इति गृह्यते। एते एव वेदस्य चतुर्विभागाः विद्यन्ते। एतेषु चतुर्षु विभागेषु छन्दोबद्धः मन्त्ररूपः यः समूहः अस्ति, येषां वैदिकदेवतानां स्तुतिपरकाः वैदिकमन्त्राः सन्ति। ते एव वैदिकमहर्षिभिः तेषां साक्षात्कृतः स एव मुख्यविभागः संहिताशब्देन इत्यभिधीयते, व्यवह्रियते वा। यथा ऋक्संहिता अस्ति, यजुःसंहिता अस्ति, सामसंहिता अस्ति, अथर्वसंहिता च। अस्मिन् पाठे अस्माभिः वेदस्य संहिताविषये, आरण्यकविषये, ब्राह्मणविषये, सूत्रग्रन्थविषये च ज्ञास्यन्ति। एते उक्ताः ये संहिताग्रन्थाः सन्ति चतुर्षु वेदेषु, एतेषां मृगादीनां चतुर्णामपि वेदानाम् आविर्भावः यज्ञपुरुषाद् एव अभवत्। अत्र भगवती श्रुति एव प्रमाणम्। यथा ऋग्वेदस्य पुरुषसूक्ते सूक्तिरस्ति, तस्माद् यज्ञात् सर्वभूतऋचः सामानि जगिरे छन्दांसि जगिरे तस्माद् यदुस्तस्माद् अजायतो। तस्मात् यज्ञात् यः आहुतिः तत् आहुतिनः ऋचः उत्पन्नानि भवन्ति। छन्दांसि ते एव उत्पद्यन्ते। तस्माद् यजुः तस्मात् अजायतो अर्थात् उत्पद्यते। अपि च यस्माद् ऋचो अपातक्षनो यजुः यस्मात् अपाकसन् समानि यस्य लोमानि अथर्वाङ्गिरसो मुखं स्कम्भं तं ब्रूहि कतमः सुदेव सः। स एव अयमेव श्रुतिः इदमेव कथयति। ऋचः सन्ति, ते ऋचः यज्ञपुरुषात् यज्ञात् एव उत्पद्यन्ते। भिद्यन्ते धर्मादयः पुरुषाः यैस्ते वेदाः। यत्र धर्मविषयकाः वार्ताः सन्ति स एव वेदः इति बहुवृचप्रातिशाख्ये वेदशब्दस्यार्थः अभिहितः। अपौरुषे वाक्यं वेदः। सायणाचार्येण वेदस्य इदं लक्षणं कृतं। वेदस्य कः साधनमस्ति? इष्टप्राप्ति अनिष्ट परिहारयोः यः अलौकिकं साधनं यो वेदयति अर्थात् ज्ञापयति स एव वेदः। सायणाचार्येण महोदयेन वेदभाष्यभूमिकायाम् अभिहितं, प्रमाणञ्च प्रस्तुतं। यथा प्रत्यक्षेणानुमित्या वा यस्तुपायो न विद्यते एवं विन्दन्ति वेदेन तस्माद् वेदस्य वेदता। प्रत्यक्षप्रमाणेन, अनुमानप्रमाणेन वा यस्य उपायः न विद्यते किन्तु वेदे तस्य उपायः अस्ति, अयमेव वेदस्य वेदता, श्रेष्ठता। वेदपदेन तु संहिता, ब्राह्मणम्, आरण्यकम्, उपनिषद इति चतुर्णां ग्रन्थानां बोधो भवति। एते चत्वारो विभागाः चतुर्षु वेदेषु समुपलभ्यन्ते। ऋग्वेदे, यजुर्वेदे, सामवेदे, अथर्ववेदे च। तत्र पठनीयाः विषयाः, तत्र अस्माभिः सर्वप्रथमं संहिताग्रन्थानां विषये ज्ञास्यन्ति। तदुत्तरं ब्राह्मणग्रन्थानां परिचयः, तेषां रचनाकालस्य विषये पठिष्यन्ति। तत्पश्चात् आरण्यग्रन्थानां परिचयः, तदुत्तर उपनिषदां परिचयः, उपनिषदपरिचयानन्तरं सूत्रग्रन्थानां परिचयः अस्माभिः पठिष्यन्ति। तत्र सर्वप्रथमं संहिताग्रन्थानां विषये
पूर्वम् अस्माभिः उक्तं वेदाः, वेदस्य चत्वारो विभागाः, ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदश्च। समेषां वेदानां संहिताग्रन्थाः अपि सन्ति। यथा ऋग्वेदस्य संहिता ऋग्वेदसंहिता नाम्ना प्रसिद्धा। सर्वप्रथमं ऋग्वेदस्य विषये अस्माभिः ज्ञास्यन्ति। ऋक्संहितायां स्तुतिपरकाः मन्त्राः सन्ति, तेषां मन्त्राणामेव संग्रहः विद्यते। वेदे ऋत्विजा आधारेण मन्त्राः सङ्कलिताः। यथा यज्ञकार्यस्य सम्पादकाः चत्वारो ऋत्विजः भवन्ति। होता ऋग्वेदस्य ऋत्विजः, अधर्यु यजुर्वेदस्य ऋत्विजः, उद्गाता सामवेदस्य ऋत्विजः, ब्रह्मा अथर्ववेदस्य ऋत्विजः। यज्ञस्यावसरे कस्यापि देवविशेषस्य स्तुतौ होता मन्त्रान् सविधिम् उच्चारयति। तत् उच्चारयन् तस्य देवस्य आवाहनं करोति। होता इत्याख्यस्य ऋत्विजः कार्यसम्पादका अभीष्टाः मन्त्राः ऋग्वेदे सङ्कलिताः। ऋग्वेदस्य शाखा महर्षि पतञ्जलिना, यः व्याकरण महाभाष्यस्य रचयिता, ते ऋग्वेदस्य 21 शाखानाम् उल्लेखः कृतः, किन्तु इदानीं केवलं शाकलशाखा एव उपलभ्यते। शाकलशाखायाः यः पाठकभेदः अस्ति तस्य मण्डलक्रमः अस्ति, अष्टकक्रमः अस्ति। अष्टकक्रमः, मण्डलक्रमः। शाकलशाखा शाकलसंहिता नाम्ना सा प्रसिद्धा। तस्य भेदः पूर्वम् अष्टकक्रमः कः अस्ति इति विषये ज्ञास्यन्ति। अष्टक्रम वर्गीकरणानुसारं ऋग्वेदे अष्टमितानि अष्टकानि, एकैकस्मिन् अष्टके 8 अध्यायाः सन्ति। संकलनया 64 मिताः अध्यायाः भवन्ति। तथा च 24,200 मिताः मन्त्राः सन्ति अष्टकक्रमे। किन्तु मण्डलक्रम वर्गीकरणानुसारं ऋग्वेदे 10 मितानि मण्डलानि, तत्र 28,000 मितानि सूक्तानि सन्ति। 52,510 मिताः मन्त्राः सन्ति। मन्त्राणां यः समूहः विद्यते स एव सूक्तः, सूक्तानां यः समूहः स एव मण्डलः इत्युच्यते। यजुर्वेदस्य परिचयः। यजुर्वेदोऽपि वेदस्य एव भागः अस्ति। अत्र यजुर्वेदसंहितायां कर्मकाण्डविषयकाः मन्त्राः सन्ति। इयम् अधर्यु इत्याख्यस्य ऋत्विजा। कर्तव्यप्रतिपादकानां गद्यात्मकमन्त्राणां समूहः अत्र यजुर्वेदसंहितायां सन्ति। अधर्यु इत्यभिधेयस्य ऋत्विजः कर्तव्यमस्ति यज्ञानुष्ठानानां कार्यसम्पादनम्। अतः यजुर्वेदः साक्षात् यज्ञानुष्ठानानि अभिसम्बध्यते। यजुर्वेदो द्विविधः, शुक्लयजुर्वेदः, कृष्णयजुर्वेदः। शुक्लयजुर्वेदस्य शाखा माध्याह्निनी शाखा, यह उत्तरभारते प्रसिद्धा। कृष्णयजुर्वेदः दक्षिणभारते प्रसिद्धः। शुक्लयजुर्वेदस्य सम्प्रति 2 शाखे, तयोश्च एकैके संहिते उपलभ्यते। माध्याह्निनी, यस्य अपरनाम वाजस्नेयी शाखा, कर्णशाखा, कर्णभेदात्। माध्याह्निनी शाखा उत्तरभारते, कर्णशाखा च दक्षिणभारते प्रचलिता। यजुर्वेदमन्त्राणां संहिता वाजस्नेयी संहिता नाम्नापि प्रसिद्धा। अत्र यजुर्वेदसंहितायां 40 मिताः अध्यायाः सन्ति। शुक्लयजुर्वेदसंहितायाः एकं ब्राह्मणमपि अस्ति, यस्य नाम शतपथब्राह्मणम्। एकम् आरण्यकमस्ति, यस्य नाम बृहदारण्यकम्। 2 उपनिषदौ, ईशोपनिषत्, बृहदारण्यकोपनिषत् च वर्तन्ते। तस्य ईशावास्योपनिषद् इत्यत्र 20 मन्त्राः सन्ति।
सर्वप्रथमम् ईशावास्यमिदं सर्वं यत्किञ्चित् जगत्यां जगत् तेन त्यक्तेन भुञ्जीथा मागृधः कस्यचित् धनम्। त्यागस्य भावनायाः विचारः ईशावास्योपनिषद् इत्यत्र विद्यते। कृष्णयजुर्वेदः। कृष्णयजुर्वेदस्य मन्त्राणां संहितायाः चतस्रः शाखाः उपलभ्यन्ते। तत्र प्रथमं तैत्तरीय शाखा, मैत्रायणी शाखा, काठक शाखा, कपिष्ठल शाखा इति भेदात् चतस्रः शाखाः सन्ति। तैत्तरीय संहिता दक्षिण भारते प्रसिद्धा। कृष्णयजुर्वेदस्य एकमेव अस्ति ब्राह्मणं तैत्तरीय ब्राह्मणं, तथा च एकमेव आरण्यकं तैत्तरीय आरण्यकं। तत्र तैत्तरीय आरण्यके द्वितीय प्रपाठके स्वाध्याय संध्या यज्ञोपवीत पंचमहायज्ञानाम् इत्येतेषां वर्णनम् अस्ति। अस्य सन्ति चतस्रः उपनिषदः: तैत्तरीयोपनिषत्, मैत्रायणीयोपनिषत्, कठोपनिषत्, श्वेताश्वतरोपनिषत् च। शुक्लयजुर्वेदस्य विभागाः: माध्याह्निनी शाखा, काण्वशाखा। कृष्णयजुर्वेदस्य विभागाः: तैत्तरीय, मैत्रायणी, काठक, कठ, कपिष्ठल इति मया पूर्वमेव उक्तम्। यजुर्वेदस्य इति मया पूर्वमेव उक्तम्। यजुर्वेदस्य यः प्रतिपाद्यविषयः अस्ति, कर्मकाण्डमस्ति, यज्ञकर्तारित्युक् अधर्युः नाम्नोच्यते। ऋग्वेदे अधर्यविषये उक्तं यत् सः यज्ञस्य संयोजकः निष्पादकश्च भवति, अतः सः यज्ञस्य प्रमुखो भवति। यज्ञस्य मात्रां विमीत उतत्वः अधर्यशब्दं व्याचक्षेण यास्काचार्येण अध्वरं युनक्ति। अध्वरस्य नेता अर्थात् सः यज्ञस्य नेता भवति, स एव यज्ञं सम्पादयति। तत्पश्चात् अस्माभिः सामवेदस्य परिचयः इत्यस्मिन् विषये पठिष्यन्ति। सामवेदसंहितायाम् उद्गाता नाम्नो ऋतुजः कृते मंत्राः समाम्नाताः। उद्गाता यज्ञेषु मंत्रान् उच्चस्वरेण गायति, अतः सामवेदसंहितायां गेयाः एव मंत्राः समाम्नाताः। स एव साम। साम्नः कृते गीतिः युक्तत्वं निरबाधं भवति। ऋग्वेदस्य मंत्राः यदा विशिष्टगानपद्धत्या गीयन्ते तदा तेषां नाम साम भवति। गीतिषु समाख्या आङ्गुष्यं साम। उक्तिरस्ति सामवेदस्य गानं विना यज्ञः पूर्णो न भवति, अतः सामगानस्य अत्यावश्यकता भवति। सामवेदस्य विभागाः जैमिनीय शाखा, कौथुमीय, राणायनीय शाखाः सन्ति। महर्षि पतंजलि मतानुसारं सामवेदस्य 1000मिताः शाखाः आसन्। तत्र सम्प्रति तिस्रः एव शाखाः उपलभ्यन्ते: जैमिनीय, कौथुम, राणायनीय भेदात्। एताः शाखाः गुर्जर अर्थात गुजरात राज्ये, महाराष्ट्र, कर्नाटक प्रादेशिक ये ब्राह्मणेषु मध्ये प्रचलिताः सन्ति। उक्त संहिताः द्विधा विभक्ताः सन्ति: पूर्वार्चिक, उत्तरार्चिक भेदात्। तत्र सामगानस्य वेदसम्बद्धाः चत्वारः ब्राह्मणाः उपलब्धाः सन्ति। ताण्ड्य, षड्विंश, सामविधान, जैमिनीय ब्राह्मण भेदात् चत्वारः ब्राह्मणग्रन्थाः सन्ति सामवेदस्य। सामवेदस्य शाखा पूर्वं मया उक्तं। सामवेदस्य द्वौ आरण्यकौ ग्रन्थौ छान्दोग्य आरण्यकं, तवलकार आरण्यकं च। तत्र द्वे उपनिषदौ छान्दोग्योपनिषत्, केनोपनिषत् च। सामवेदस्य एते द्वे उपनिषदौ स्तः। सामगानं। सामान्यतया सामगानस्य पञ्चभक्तयः विभागाः भवन्ति: प्रस्ताव, उद्गीत, प्रतिहार, उपद्रव, निधनानि। एतानि एव भक्तयः। अत्र
हिंकारः ओंकारश्च युज्यते तदा सप्त भवन्ति। यदा मंत्रस्य पूर्वे हिंकारस्य उच्चारणम् ओंकारस्य उच्चारणं भवति एतानि एव भक्तयः सप्त भवन्ति। पूर्वं मुख्यतया यः पञ्चभक्तयः सन्ति तेषां विवरणं प्रस्तूयते। सामगानस्य सर्वप्रथमा भक्तिरस्ति प्रस्तावभक्ति। मंत्रस्य प्रारंभिकः भागः यदा हुं शब्दादयं प्रारभ्यते, मंत्रस्य आरंभे यदा हुं शब्दात् प्रारभ्यते तदा प्रस्तावः भवति। उद्गीतः साम्नः प्रधान ऋत्विक् उद्गाता एनं गायति। अस्यारम्भः उं शब्दात् भवति। प्रतिहारः, प्रतिहार शब्दस्य अर्थो भवति संकलनकर्ता, संग्रहकर्ता, प्रतिहर्ता। ऋत्विगेन गायति, सा संग्रहं करोति पश्चात् गायति। उपद्रवः, यमुद्गाता गायति तदेव उपद्रवः। यः उद्गाता गानं करोति तदेव उपद्रव नाम्नापि ज्ञायते। निधनं किं भवति? प्रस्तोता, उद्गाता, प्रतिहर्ता त्रयोपि मिलित्वा एव अस्य गानं कुर्वन्ति। अर्थात् प्रस्तोता, उद्गाता, प्रतिहारः मिल संग्रहेण समूहरूपेण यस्य गानं, यस्य मंत्रस्य गानं कुर्वन्ति तदा निधनं भवति। स एव प्रस्तावः, उद्गीतः, प्रतिहारः, उपद्रवो, निधनः इति नाम्ना प्रसिद्धः। तत्पश्चात् अथर्ववेदस्य परिचयः। अथर्ववेदसंहितायां यज्ञेषु जायमानानां विघ्नानां निवारणोपयुक्ताः मंत्राः समाम्नाताः। विघ्न विघातार्थं कृतं मंगलम। मंगलाचरणानन्तरमपि किंचित् विघ्नाः भवन्त्येव। अत्र ब्रह्मा इत्याख्यस्य ऋत्विजः कृते मंत्राः निर्दिष्टाः। अथर्ववेदे ब्रह्मा यज्ञस्य अध्यक्षो भवति। सः यज्ञस्य निरीक्षणं करोति। यज्ञानुष्ठाने त्रुटौ जातायां ब्रह्मा तत्कालमेव तस्य त्रुटेः समाधानं करोति। प्रायश्चित्तादिकस्य विधानं करोति। त्रुटौ भवति, दोषः भवति, दोषस्य प्रायश्चित्तमपि भवति। त्रुटौ सत्यां ब्रह्मा मंगलसूचकान् मंत्रान् उच्चार्य समुपस्थितं विघ्नं निवारयति। अथर्ववेदे 20 काण्डानि सन्ति। तत्र अथर्ववेदस्य विभागाः द्वे शाखे एव उपलभ्यते, पिप्पलादशाखा, शौनकशाखा च। तत्र महर्षिणा पतञ्जलिना व्याकरणमहाभाष्ये नवधा अथर्वणो वेदः इत्युक्तम्। अथर्ववेदस्य 9 शाखानाम् उल्लेखः कृतः। पिप्पलाद शाखा मौद, स्तौद, शौनक, जालज, जलद, ब्रह्मवद, देवदर्श, चारण इत्यादि भेदात् वैद्य भेदात् 9 शाखाः सन्ति अथर्ववेदस्य। किन्तु इदानीं पिप्पलाद शाखा, शौनक शाखा, मौद शाखा इत्यादि उपलभ्यन्ते। ग्रन्थानां परिचयानन्तरं ब्राह्मणग्रन्थानां परिचयः तत्र प्रस्तूयते। ब्राह्मणसाहित्यं पुरा अतीव विस्तीर्णमासीत्। पुरा अर्थात् प्राचीनकाले। किन्तु सम्प्रति अधुना अनेके ब्राह्मणग्रन्थाः कालकवलिताः सन्ति। सम्प्रति अनेकेषु सौत्रग्रन्थेषु तेषां नामानि एव उपलभ्यन्ते, ते ग्रन्थाः नोपलभ्यन्ते। नैरुक्त्यं यस्य मन्त्रस्य विनियोगः प्रयोजनं प्रतिष्ठानं विधिश्चैव ब्राह्मणं तदि इह उच्यते। यस्य मन्त्रस्य विनियोगः प्रयोजनं तस्य का विधिरस्ति, किं प्रतिष्ठानमस्ति, एतत् सर्वं ब्राह्मणग्रन्थेषु उच्यते। स एव ब्राह्मणग्रन्थाः, ते एव ब्राह्मणग्रन्थाः यत्र विनियोगः, तस्य किं प्रयोजनमस्ति, तस्य किं प्रतिष्ठानमस्ति, तस्य का विधिरस्ति, सर्वमस्ति, तदेव ते एव ब्राह्मणग्रन्थाः उच्यन्ते। वेदस्य शेषभूताः यज्ञ
यागादि मीमांसकाः ब्राह्मणग्रन्थाः प्रायेण गद्यात्मकाः एव भवन्ति। एतेषां ब्राह्मणग्रन्थानां विषयाः ऋक् यजुस् साम अथर्वेभ्यः नितरां भिद्यते, भिन्नमस्ति। ब्राह्मणग्रन्थानां प्रतिपाद्यस्य विधेः 10 प्रकाराः भवन्ति। यथोक्तं हेतुः, निर्वचनं, निन्दा, प्रशंसा, संशयो, विधिः, परक्रिया, पुराकल्पो, व्यवधारणकल्पना। उपमानं दशैते तु विषयो ब्राह्मणस्य तु हेतुः, निर्वचनं, निन्दा, प्रशंसा, संशयः, विधिः, परक्रिया, पुराकल्पः, व्यवधारणकल्पना च। उपमानम् एते एव 10 विधयः सन्ति ब्राह्मणग्रन्थेषु। तत्र प्रमुखाः ब्राह्मणग्रन्थाः। तेषां ब्राह्मणग्रन्थानां नाम्ना एव उच्चारयामि। ऐत्तरीयब्राह्मणं, साङ्ख्यायनब्राह्मणं, शतपथब्राह्मणं, तैत्तरीयब्राह्मणं, ताण्ड्यब्राह्मणं, षड्विंशब्राह्मणं, समविधानब्राह्मणं, आर्षेयब्राह्मणं, देवताध्यायब्राह्मणं, उपनिषद्ब्राह्मणं, मंत्रब्राह्मणं, छान्दोग्योपनिषद्ब्राह्मणं, संहितोपनिषद्ब्राह्मणं, वंशब्राह्मणं, जैमिनीयब्राह्मणं, गोपथब्राह्मणं च। तत्पश्चात् आरण्यकानां परिचयः प्रस्तूयते। के सन्ति आरण्यकाः? अरण्य अध्ययनात् एतत् आरण्यकम् इतीर्यते। अरण्ये तदधीयेतो इत्येवं वाक्यं प्रचक्षते। अरण्य अध्ययनात् कारणात् एषां नाम आरण्यकमस्ति। सायणाचार्यस्य उक्तवचनानुसारेण अरण्ये पाठ्यत्वेन अस्य ग्रन्थस्य आरण्यकमिति सार्थकम् अभिधानं भवति। यतः मन्त्राणां मननस्य सर्वश्रेष्ठस्थानं ग्रामस्य दूरतः अरण्यमेव भवति। अरण्ये एव मन्त्राणां तत्त्वचिन्तनं सम्यक्तया कर्तुं शक्यते। अतः अनेन कारणेन अध्ययने पठनकारणात् येषां नाम आरण्यकम्। उपनिषदां परिचयः। उपनिषत् शब्दस्तु वेदान्तशब्देन पराविद्याशब्देन वा अभिधीयते। वेदान्तसारकारः सदानन्दः आह वेदान्तो नाम उपनिषद प्रमाणम्। वेदस्य यः अन्तिमः भागः संहिता, ब्राह्मण, आरण्यक, तत्पश्चात् उपनिषदाः सन्ति। अनेन कारणेन अस्य नाम वेदान्तपि। वेदान्तो नाम उपनिषद प्रमाणम्। उपनिषद एव प्रमाणम्। उपनिषत् प्रमाणम्। तेषु उपनिषत्सु मुख्याः उपनिषदः सन्ति। ईशकेनकठप्रश्न, मुण्डमाण्डूक्यतित्तिरः, ऐत्तरेयं च छान्दोग्यं, बृहदारण्यकं। 10 एव मुख्यानि उपनिषदः सन्ति। पूर्वं शतपर्यन्तं शतोत्तर संख्या सन्ति उपनिषदः, किन्तु इदानीं केवलं 10 एव उपनिषत्सु भाष्यं आचार्यशङ्करः भाष्यमकरोत्, तदेव 10 एव गण्यते। तत्पश्चात् सूत्रग्रन्थानां परिचयः। मुख्य श्रौतसूत्राणि, गृह्यसूत्राणि, धर्मसूत्राणि, सुलभसूत्राणि च। प्रथमं श्रौतसूत्राणि। श्रौतसूत्रेषु विशालानां यज्ञानां नियमानां संग्रहो अस्ति। एते यज्ञाः दीर्घकालीनाः भवन्ति, वर्षपर्यन्तं चलन्ति, माहपर्यन्तं चलन्ति, 5 वर्षपर्यन्तं चलन्ति। तेषां यज्ञानां कः नियमः, किं विधानमस्ति, तत्र श्रौतसूत्रेषु उपलभ्यते। गृह्यसूत्राणि किमस्ति, कानि सन्ति? गृहे भवं गृह्यं, गृहस्थकर्मसम्बद्धकर्मनिरूपकं सूत्रं गृह्यसूत्रम्। तत्र सामान्योत्सवानां, जन्म, मृत्यु, विवाहादिकालेषु विधीयमानानां दैनिकजीवनस्य कर्मकाण्डानां
विशिष्टनियमानां समावेशो वर्तते। गृहसूत्रेषु एव महायज्ञानां तथा ब्रह्मयज्ञ, देवयज्ञ, पितृयज्ञ, नृयज्ञ इत्यादि तेषामपि वर्णनम् अस्ति। ते दैनिकजीवनस्य कर्मकाण्डाः सन्ति, अतः विशिष्टनियमानां समावेशः गृह्यसूत्रेषु उपलभ्यते। धर्मसूत्राणि। धर्मसूत्रेषु चतुर्णां वर्णानाम् आश्रमाणां विशेषतः राज्ञां कर्तव्यानां च प्रतिपादनमस्ति। चत्वारः वर्णाः सन्ति: ब्राह्मण, क्षत्रिय, वैश्य, शूद्र। आश्रमोऽपि चत्वारः सन्ति: ब्रह्मचर्याश्रम, गृहस्थाश्रम, वानप्रस्थाश्रम, संन्यासाश्रम। तत्र विशेषतः राज्ञां यः कर्तव्यमस्ति तस्य कर्तव्यस्य प्रतिपादनं धर्मसूत्रेषु उपलभ्यते। धर्मसूत्रेषु नीतीनां विभिन्नानां परम्परादीनां च संकेतः उपलभ्यते। बहवः रीतयः सन्ति, बहवः नीतयः सन्ति, तेषां भिन्नभिन्नपरम्पराः सन्ति। उत्तरभारते भिन्नः परम्परा, दक्षिणभारते भिन्ना। तत्र तेषां परम्पराणां यः संकेतः उपलभ्यते तत्र धर्मसूत्रेषु उपलभ्यते। सुलभसूत्राणि। सुलभसूत्रेषु वेदीनां निर्माणपद्धतिः विशेषतः प्रतिपादिता। एताः पद्धतयः आचार्याणां प्राचीनज्यामितीय कल्पना गणना प्रतिपादन परत्वादिति महत्वपूर्णा अस्ति। सुलभसूत्रेषु एव सर्वप्रथमं रेखागणितस्यापि प्रमाणं प्राप्यते। अस्तु, अस्मिन् पाठे भवन्तः संहिताग्रन्थानां विषये, तस्य संहिताग्रन्थानां प्रतिपाद्यविषयः कः, वर्ण्यविषयः कः इत्यस्माभिः अधीतं। तत्पश्चात् ब्राह्मणग्रन्थानां परिचयः, ब्राह्मणग्रन्थेषु प्रतिपाद्यविषयः, तेषां रचनाकालस्य विषये ज्ञातवन्तः। आरण्यकानां परिचयः अपि, कति आरण्यकाः सन्ति तेषां विषये ज्ञातवन्तः। आरण्यक नाम कथं सार्थकं भवति इत्यपि ज्ञातवन्तः। तत्पश्चात् उपनिषदां परिचयः, तत्र विशेष उपनिषदानां नामानि, तत्र कः प्रतिपाद्यः अस्ति, वर्ण्यविषयः कः अस्ति इत्यपि अस्माभिः ज्ञातवन्तः। तत्पश्चात् सूत्रग्रन्थेषु दैनिकयज्ञानां, वेदीनिर्माणपद्धतीनाम् अन्यानि विषयाणि ज्ञातवन्तः। अग्रिमे पाठे अस्माभिः आरण्यकग्रन्थानां विषये पठिष्यन्ति। तत्र आरण्यकस्य शब्दस्य व्युत्पत्तिः, आरण्यकग्रन्थेषु ग्रन्थानां महत्त्वं, प्रमुख आरण्यकग्रन्थानां परिचयः, तत्र प्रतिपाद्यविषयः इत्यस्मिन् विषये अस्माभिः अग्रिमे पाठे पठिष्यन्ति।